नमस्ते प्रिय प्रेक्षकाः। अत्र कल्याणवर्मणः सारावली इति ग्रन्थात् 17 अध्यायात् समुद्धृतः अयं चतुर्ग्रह योग श्लोकः अहमत्र पठामि। अत्र चतुर्ग्रह योगे आगताः ग्रहाः द्वौ शुभग्रहौ द्वौ पापग्रहौ च। अत्र शुभग्रह विषये चंद्र बुधौ आगच्छतः, पापग्रह विषये च कुजः शनी च आगच्छतः। अस्मिन् योगे जातः पुरुषः सः कीदृशः भवति इति आचार्यः सविस्तरमत्र विशदीकरोति। प्रियप्रेक्षकाः भवन्तः श्लोकमिदं पठन्तु। शूरो विमातृपितृगः दुष्कुलजो बहुकळत्रमित्रसुतः भवति सुकर्माभिरतः शशिकुजबुध सौरि संयोगे। अतः श्लोकस्य सारांशः एव वयमत्र चर्चां कुर्मः। अस्मिन् योगे जातः पुरुषः शौर्यः भवति, सः शूरवान् भवति, शौर्ययुक्तः भवति इत्यर्थः, धीरः भवति। पुनः सः विमातृपितृगः भवति। विगतः मातापिता यस्य सः विमातृपितृगः, बाल्ये एव सः मातृपितृहीनः भवति इत्यर्थः, ताभ्यां वियुक्तः भवति सः इति अस्य वाच्यार्थः। पुनः सः दुष्टकुलजातः भवति, सः दुष्कुलजः भवति। दुष्टं कुलं दुष्कुलं, दुष्कुले जातः दुष्कुलजातः। पुनः सः बहुकळत्रमित्रसुतश्च भवति, बहूनां कळत्राणां मित्राणां सुतानां च समन्वितः भवति। अस्य कळत्रविषये, सन्तानविषये, मित्रविषये च बाहुल्यानि एव अत्र द्रष्टुं शक्यन्ते। पुनः सः सुकर्माभिरतः भवति, सुष्ठु कर्म सुकर्म, सुकर्मसु अभिरतः सुकर्माभिरतः सः जनः श्रेष्ठकर्मचारी भवति इत्यर्थः। धन्यवादः।